धोती निकालि दियौ। जो धोती जो कर्ता वाक्ये धार्मिकेन कर्ता वाक्यं महापाक। धोती चारि गो। अथी के नहि देबै कि ना छै ओ जे बनै छै पाचक तकरा नहि देबै, खाली कर्ते के देबै। तऽ कर्ता के दूटा एक जोड़, कर्ता के एक जोड़ पाचक के देबै नहि यौ? आ एक जोड़ महापाक, तीन जोड़ भेलै। तीन जोड़। तीन जोड़ सब निकाल दी। हाँ। वो हमरा गड़बड़ा जाइ कखनो कखनो, एकटा ओ एगो के जोड़। ओ चूड़ी होइ छै कि लाठी होइ छै? लाठी। कल दोबारा देवल है। उसको रख के खाली गिलास उठा लो। दऽ दियौ ने। अच्छा, ग्लास किधर है? ये इसमें डालिए, ये साथ में। हमरे से करवाबै। रुक जाओ एक मिनट। दू गो। नौ ईटा छै। एकटा छै, हम भिजवा दै छी। ये लो। रुक जाओ। अच्छा, ऐसे ही। उदनुमुखाय ब्राह्मणां सज्ञां दद्यात्। उदक हमर सबके शॉर्ट भाषा अहूँ हँसियौ, ब्राह्मणो हँसाय, हुनका उद्धार करबाक ओ सज्जा दियौ। ओ कोने ब्राह्मणों के नहि दियौन आ कोनो ब्राह्मणो नहि रहू। अधिक अधिक आप हिंदी में बाबा सब 83 रुपया लगा 83। कम जतेक देर हम खर्चा करबै। गंगा जल अशुद्ध नहि छै, लेकिन एहि निमित्त आयल होइए, एहि काज गंगा जल इनका निमित्त आयल। पंडित जी दोसर अब आपको लेना पड़ेगा। चैन आप लाए किसी को? ओम ओम अपवित्रः अपवित्रः पवित्रो वा पवित्रो वा सर्वा सर्वा अवस्थां अवस्थां गतोऽपि वा यस्मरेत् यस्मरेत् पुनरे काक्षन् शवाश्च शवाश्च यन्त्रः यन्त्रः शुचिः शुचिः ओम ॐ पुण्डरीकाक्ष पुण्डरीकाक्ष पुनातु पुनातु जय गंगा जय विष्णु पुत्राय मातुः ओम प्रेतस्य प्रेताय प्रेताय दशगात्र निमित्तक पिण्डदान कर्म ओम ओम देवताभ्यः देवताभ्यः पितृभ्यश्च पितृभ्यश्च महायोगिभ्यः एव च नमः नमः स्वाये स्वाये स्वाधाये स्वाधाये नित्यमेव नित्यमेव भवन्तु ते भवन्तु ते। ओम ॐ देवताभ्यः देवताभ्यः पितृभ्यश्च देवेभ्यश्च महायोगिभ्यः महायोगिभ्यः एव च एव च नमः नमः स्वाये स्वाये स्वाधाये स्वाधाये नित्यमेव नित्यमेव भवन्तु ते भवन्तु ते। ओम ॐ देवताभ्यः देवताभ्यः पितृभ्यश्च पितृभ्यश्च महायोगिभ्यः महायोगिभ्यः एव च एव च नमः नमः स्वाहाये स्वाहाये स्वाधाये स्वाधाये नित्यमेव नित्यमेव भवन्तु भवन्तु ते। ते। उसके पुनातु अच्छा तो ये हम सब अथी कर मतलब भगवान की पूजा कर है ना, आ ई फिर ई कर ई कुछ अतः किया रखी ई महत्व छै। ई पवित्र पुरुष ही करते। अच्छा मैं की पवित्र बल बना उनको बल ओमद्य ओम अद्य शाण्डिल्य शाण्डिल्य गोत्राय गोत्राय मातु नोमुदेवेन प्रेताय अत्र अत्र अत्यवणे अत्यवणे अत्र अत्र अत्रावणे अत्रावणे निक्षते निक्षते मया मया दीयते दीयते तमोप नमोप तिष्ठताम् तिष्ठताम्। उठाओ आधा जल तथा राखू जता के सब निकाल कर राखू, वो कुछ निकालू आता खाता राधे राधे। हाँ हाँ कहू। हाँ हाँ ठीक छै, अपन सुनलियौ। हाँ ठीक। पंडित जी नहीं भेटला, पंडित जी नहीं भेटला, पंडित जी नहीं भेटला ने। पंडित जी कतहु दुआरे कागज नहीं भेटल। हाँ तुलसी जी नहीं भेटला, तुलसी जी चलि गेल छलथि कतहु। हाँ, उनके माध्यम से लेने रही ने। हाँ कहू हैं? हाँ, अब हम अहाँके 10 मिनटमे फोन करै छी, आवाज नहि अबैए। हाँ हाँ कहू कहू। नहीं रहता चढ़ा कांचे रहता हूँ चढ़ा। बिल्कुल निश्चित निश्चित। ई बेचारी बदरपुर से आगू से एखन फोन केलक। अच्छा। आ कहलक जे अहाँके 11:30 भेट जायब केना यौ कि साहब हम भेट। अच्छा हाँ। हम कहलियै नो, हमरा घर आउ, तखन जाउ, अहाँ नहि खाउ। मानि गेलहुँ, एते दूर से एलहुँ। अपने सबके अन्न किया नहि खायल जाइ छै? महादेव दान देलियै नया तरह गुरु के हम किया नहि खाइ, प्रसाद तेल पात की बुझलियै, तो प्रसादे पर दियौ। गुरु के सब गुरु के सब नहि खा दियौ। हाँ बिल्कुल चानन लऽ लिअ। ओमत्य ओमत्य ओम अद्य शाण्डिल्य शाण्डिल्य गोत्राया मातु नोमलेवेन त्रेताया हाँ पाँचम सर्व सर्व नहीं जानु जानु जंघा जंघा पादपूरक पादपूरक पंचमः पंचमः पिण्डस्ते पिण्डस्ते मया मया दीयते दीयते तमोप तमोप तिष्ठताम् तिष्ठताम्। तदियो सही पता। हाँ हाँ कतेक लऽ लिअ। ओमत्य ओमत्य ओम अद्य शाण्डिल्य शाण्डिल्य गोत्राया गोत्राया मातु नोमलेवेन त्रेताया एतानि एतानि गन्धपुष्प धूपदीप सिन्दूर सिन्दूर भूषण भूषण अलङ्कृत अलङ्कृत तमोप तमोप तिष्ठताम्। तिष्ठताम्। ओमद्य ओम अद्य शाण्डिल्य शाण्डिल्य गोत्राया मातु नोमलेवेन विमला त्रेताया अत्र अत्र प्रत्यावणे प्रत्यवणे वीक्ष्यते वीक्ष्यते मया मया दीयते दीयते तमोप तमोप तिष्ठताम्। तिष्ठताम्। हाँ बगल दियौ। हाँ, फसल दियौ, हाँ, पैसा पढ़ लेलियै ने? हाँ, देखियौ ने कते सुन्दर पैसा दूर से पीपरा के पात आ अथी भात तीनू के लिंक लगै छै। सब पर जो फसै छै ओ जल लगाउ। की लऽ लिअ? बिल्कुल चानन लऽ लिअ। ओमद्य ओम अद्य शाण्डिल्य गोत्राया मातु त्रेताया दत्तै तदन पौणादिक मक्षज्य मस्तु। नहीं कर दिया। दो दिन। मया दीयते तमोपा आजू सर आजू। अच्छा सब व्यक्ति गोमध्य शाण्डिल्य गोत्राया मातु एताया दशगात्र निमित्तक पिण्डदान कर्म प्रतिष्ठार्थम् एतावत् द्रव्यमूल्यक रजतं चन्द्रदेवतं पराशर गोत्राय वरुण शर्मणि ब्राह्मणाय दक्षिणां दातृ मम सिद्धेत्। अपनो खाओ सबसे नहीं खाए तो धीरे धीरे खाओ। हम तो से खा सकते हैं। बनाबै नहि दुनू नहि होइ छै, बजै छै तऽ बलबुनिया तऽ छोटे रहै छै, पलवान के कतऽ नहि रहै छै। छोड़ि दियौ ने कतौ आर से देख लेब, बलबुनिया के काज छोड़ि दियौ। हाँ, बलबुनिया छोड़ि दियौ, अथी लऽ लियौ। 9 9 हाँ, ठीक। हाँ, 40 लिखल छै। अदरक ई सब नहीं, ई नहि कराही। कराही की कहीं लिखल जाइ छै। कोनो भी जहाँ भी करिए, तीन गो तीन टाइप के करिए। दही, भट्टी, दूटा मिठाइ देलियै की? हाँ खाउ अहाँ, और लेब अहाँ ले लेब, ओहिपर ठीक। ओतऽ अछि। ओहिपर ठीक छै, ओहिपर ठीक छै। ठीक छै, अहाँ खाउ। ओहिमे दूध राख दियौ, दूध राख, दूध चीनी सब राख दियौ। हाँ छै, मिलल छै मीठा। कनी खा के बस बस बस। चीनी डाल, चीनी डाल दै छी। बस ठीक, मिला दियौ, ठीक खाउ। बर्तन कर दीप नहि जरायब एखन? जरेबै नहि, अभी सब। जरा कऽ धऽ दियौ ने, जरैत रहतै, होइत रहतै काज। हाँ। पुरानी माला हटा देते पहले। पहिने मंत्र पढ़िए ने। ओम ओम अस्यां अस्यां संध्यायां संध्यायां सन्ध्यायां अमुक गोत्रस्य शाण्डिल्य गोत्रस्य मातुः मातुः नाम लेबनि। प्रेत इदं जलं ते मया दीयते तवो प्रतिष्ठताम्। दूध लिया। ओम अस्यां संध्यायां अमुक गोत्राय शाण्डिल्य गोत्राय मातुः नाम्न्यों प्रेताय इदं दुग्धं ते मया दीयते तवो प्रतिष्ठताम्। प्रेम से बोलिए विष्णु भगवान की जय, गरुड़ भगवान की जय। जय। गरुड़ोवाच यम मार्गमतिक्रम्य गत्वा पापी यमाले कीदृशं भुक्ते तन्मे कथय केशव। जय। दुई अध्याय पढ़े गेलियै, दू अध्याय एखन हेतै तऽ नहि भऽ सकै छै समापन। एहि दुआरे कि बाद वाला अध्याय सब पर नमहर नमहर छै, ई अध्याय शुरुआती दौर के सब छोट छै, तैं तीन टा के तऽ शुरू जुनि होइ छै, तीन टा के करै छै। तहन आब कनि सवेरे आयलो करियौ। एगो केलाके बाद आधा घंटा तऽ ओहिना बैसऽ पड़ै छै। 3 बजे अहाँ नहीं आयल छै तहन ने 4:30। 3 बजे आयल। कर्म विभाग 10 मनुष्य कखनो दिक्कत बुझाय तऽ कनि कुछ ऊपर नीचा कऽ देबै, जतऽ अहाँके एखन तऽ बड। ओम इदं दुग्धं पिब। हाँ ये बात तो सही है। आ गर्मी छै, गर्मी में पंखा तऽ चलबे करतै। बेसिए करै छी, एते ठंडा घर छै, मतलब एहन जीवन जीवे छी कूलर की पंखा टेबल फैन रहे और एक गर्मी में लाइट ना मर जाए। फूल लगी पश्य।